एतावत्पर्यन्तं का कथा सञ्जाता इत्युक्ते पाण्डवाः मृगं हरिणम् अन्विष्यन्तः तत्र वने अटनं कुर्वन्ति। तर्हि तत्र शान्ताः ते जलं पश्यन्तः एकैकं जलाशयं समीपे आगच्छन्ति। आदौ सहदेवः नकुलः आदौ सहदेवः अनन्तरं नकुलः अनन्तरम् अर्जुनस्य अपि इदानीं पतनं भवति। वारितः तु अब्रवीत् पार्थो दृश्यमानो निवारय यावद्बाणैर्भिन्नः पुनर्नैवं वदिष्यसि। दृश्यमान प्रत्यक्षं यत् पुरतः प्रकटीभूत्वा निवारय मम निवारणं कुरु यावत् तावद् अहं बाणैः त्वां निर्भेदनं करिष्यामि तव अनन्तरं पुनः न एवं वदिष्यसि। एवमुक्त्वा ततः पार्थः शरैः अस्त्रानुमन्त्रितैः ववर्षतां दिशं कृत्स्नां शब्दवेदं च दर्शयन्। शब्दवेद नैपुण्यं दर्शयन् सः कृत्स्नां सर्वदिशं ववर्ष बाणवर्षणं कृतवान्। कीदृशः बाणाः आसन् इत्युक्ते कर्णीनालीकनाराचान् उत्सृज्यन् भरतर्षभ अनेकैरिषसङ्घातैः अन्तरिक्षे ववर्षः। अनेक विविध प्रकारान् बाणान् सः अन्तरिक्षे ववर्ष आकाशे तस्य वर्षणं कृतवान्। अनन्तरं यक्ष उवाच यक्षः वदति किं विघातेन ते पार्थ प्रश्नानुक्त्वा ततः पिब अनुक्त्वा तु ततः प्रश्नान् पीत्वैव न भविष्यसि। किं विघातेन ते पार्थ हे पार्थ विघातेन बाणैः घातनेन किं प्रयोजनं किमपि प्रयोजनं नास्ति। प्रश्नान् उक्त्वा ततः पिब मम प्रश्नान् उक्त्वा इत्युक्ते उत्तरं दत्वा अनन्तरं जलं पिबतु। अनुक्त्वा च पिबन् प्रश्नान् पीत्वा एव न भविष्यसि। अनुक्त्वा च पिबन् अनुक्त्वा प्रश्नान् प्रति उत्तरं अदत्वा उत्तराणि न दत्वा तथा अनुक्त्वा तथा प्रश्नान् यदि जलं पिबसि उत्तराणि अदत्वा यदि जलं पिबसि पीत्वा एव न भविष्यसि। पीत्वा एव तत्क्षणमेव यदा जलपानं करोषि
तत्क्षणमेव न भविष्यसि इत्युक्ते तव अस्तित्वमेव मरणं भवति, अस्तित्वमेव न भवति। नमस्कारः। यदि प्रश्नान् यदि उत्तराणि दत्त्वा अदत्वा एवमेव जलं पिबसि चेत् तर्हि किं भवति? पीत्वा एव जलं पीत्वा एव तत्क्षणमेव न भविष्यसि, तव अस्तित्वमेव न भवति, अनन्तरं तत्क्षणमेव मरिष्यसि इति। वैशम्पायनो वदति, वैशम्पायन उवाच, वैशम्पायनः व्यासशिष्यः महाभारतस्य वाचनकारः, कथाकारः। सः वदति किं? स तु अमोघानिषून्मुक्त्वा तृष्णया अभिप्रपीडितः अविज्ञायैव तान् प्रश्नान् पीत्वैव निपपातः। सः अर्जुनः एवमुक्तः, सः तु अमोघान् इषून् मुक्त्वा, अमोघ इत्युक्ते किम्? बहु बृहत् अथवा दोषं विना अजीतः अमोघशस्त्र वयं वदामः अमोघशस्त्र। यथा भगवद्गीतायां शक्तिवान् यथा भगवद्गीतायाम् अस्ति श्लोकः, मोघं स पार्थ जीवति, मोघं स पार्थ जीवति। मोघ इत्युक्ते विफलम् इत्युक्ते व्यर्थम् इति। अमोघ इत्युक्ते व्यर्थ न भवति। यथा रामबाणः कदापि मोघ न भवति, अमोघ, तस्य फलं तु भवत्येव इति। सः तु अमोघान् इषून् बाणान् मुक्त्वा तत् क्षेपणं क्षिप्त्वा तृष्णया अभिप्रपीडितः इषून् मुक्त्वा, अमोघान् इषून् मुक्त्वा, तत् सर्वं इषून् मुक्त्वा बाणान् मुक्त्वा तृष्णया अभिप्रपीडित्य, तृष्णया इत्युक्ते पिपासया अभिप्रपीडितः बहुपीडितः अविज्ञाय एव तान् प्रश्नान् पीत्वैव निपपातः। अविज्ञाय इत्युक्ते तस्य अवदासीन्यं कृत्वा, तस्य प्रति अलक्ष्यं कृत्वा, तस्य वाचं प्रति, वक्षस्य वचनं प्रति अनवधानं कृत्वा तान् प्रश्नान् अविज्ञाय तस्य प्रति अलक्ष्यं कृत्वा पीत्वा एव निपपात। जलं पीत्वा। अविज्ञा इत्युक्ते किम्? अविज्ञा इत्युक्ते अवज्ञा, अविज्ञाय अवज्ञा, ओके, इत्युक्ते तं प्रति अलक्ष्यं, नेग्लेक्टिङ्ग् इट्। लक्ष्य न दत्वा यदि भवान् जलं पिबति तर्हि भवान् पतति इति यक्षः पूर्वम् उक्तवान् अस्ति। इदानीं सः अर्जुनः तथैव करोति। इषून् मुक्त्वा बाणान् तु मुक्त्वा तृष्णया, बाणं तु
बाणमोचनं तु कृतवान्, परन्तु इदानीं तृष्णा अपि अस्ति, पिपासा अस्ति, तया प्रपीडितः, तौ प्रश्नान् न श्रुतवान्, तस्य अवज्ञां कृत्वा तत्तैव पीत्वा जलं पिबति सः, जलं पीत्वा एव इत्युक्ते तत्क्षणमेव जलपानानन्तरं तत्क्षणमेव निपपातः अदौ भूमौ पतितवान्. So Arjuna also he tried, he left, he threw the arrows, but he was too much thirsty and he did not pay attention to the questions, or he just neglected them, and then he fell down immediately after drinking the water. अत्र पाठान्तरम् अस्ति अवज्ञा इति अस्ति, अविज्ञानम्, अवज्ञाय एव अवज्ञां कृत्वा इत्युक्ते तस्य सम्मानं कृतवान्, न श्रुतवान्, अलक्ष्यं कृत्वा. अग्रे महोदय. अथाब्रवीत् भीमसेनं कुन्तीपुत्रो युधिष्ठिरः नकुलः स देवश्च बिभत्सुश्चापराजितः चिरं गतास्तो यहेतोर्न चागच्छन्ति भारत तांश्चैवानय भद्रं ते पानीयं च त्वमानय. सो अथ अब्रवीत् भीमसेनं कुन्तीपुत्रः युधिष्ठिरः नकुलः सह देवश्च बिभत्सु च अपराजितः. सो अथ अब्रवीत् भीमसेनं. सो कुन्तीपुत्र युधिष्ठिर इदानीं भीमसेनं प्रति भीमसेनं वदति नकुलः सदेवश्च बिभत्सुः च अपराजितः. अत्र किञ्चित् संशयः अस्ति. बिभत्सु च अपराजितः चिरं बिभत्सु अर्जुनस्य अपरनाम. बीभत्सुः इति अर्जुनस्य अपरं नाम. ओके. तर्हि सः अस्ति तथा बिभत्सु. सो अपराजित इत्युक्ते नकुलः सहदेव अर्जुनः सर्वे चिरं गतः बहुवारं चिरं गतास्तो यहे तोर्न. सो चिरं गताः तो चिरं गताः समापयामः. नकुलः सहदेवः च बीभत्सुः इत्युक्ते अर्जुनः. बीभत्सु तस्य पदस्य अर्थः कः? बीभत्सुः न बिभति कस्मात् अपि. येन शत्रवः बिभ्यति, येन शत्रवः अथवा यस्मात् शत्रवः बिभ्यति, भयं विन्दन्ति, सः बीभत्सुः, भयं ददाति, बहु भयं ददाति इति. यः शत्रुं भयं ददाति सः बीभत्सु. ओके. अर्जुनः इति अपराजितः. पराजितः इत्युक्ते अजितः. युद्धे न कभी युद्धे सर्वदा विजयं
तो प्राप्नोति सः पराजितः खलु अपराजितः तादृश अर्जुनः ओके त्वं चिरं गताः सो बहुवारं भवती सर्वे त्रय भ्राता बहुवारम् इत्युक्ते बहुकालं बहुकालेन न प्रत्यागच्छन्ति गताः तोय हेतोः नः तोय अत्र किञ्चित् संशयमस्ति गताः जलं हेतुः इत्युक्ते जलम् आनेतुं गन्तव्यं जलम् आनेतुं गतवन्तः पुनः न आगतवन्तः न च आगच्छन्ति गन्तवन्तः पुनः न आगच्छन्ति तांश्चैवानय भद्रं ते तान् सो भवान् गच्छतु सर्वान् आनय पानीयमपि त्वम् आनय भद्रं ते तव भद्रमस्तु तव मङ्गलमस्तु स्वस्त्यस्तु किं तव भद्रम् इत्युक्ते कुशलं मङ्गलं कल्याणम् अस्तु इत्युक्ते परिणामः सुखकरः भवतु इति तव कार्यं सफलं भवतु so like we say wish you all the best be safe good luck चिरं गतास्तोय हेतोः तोय हेतुः तोयकारणात् जलकारणात् गताः ते जलम् आनयनार्थं गताः ते न आगच्छन्ति भारत हे भारत इति भीमसेनस्य प्रति वचनं भारत इत्युक्ते भरतकुले सञ्जातः भरतः कः भरत पूर्वजः कः आसीत् भरतः शकुन्तलायाः पुत्रः दुष्यन्तस्य पुत्रः ताश्च एव आनय भद्रं ताश्च इत्युक्ते गतात् सर्वान् आनय भीमसेनं प्रति प्रार्थना तान् अपि आनय पानीयमपि आनय अहम् अत्रैव उपविशामि so Yudhishthira Kunti's son Yudhishthira is addressing Kunti's son another his brother Bhimasena. Nakula, Sahadeva, Arjuna, they are all gone for long to bring the water. They are not coming back yet. So you go and bring them back and also bring the water. अग्रे वसुमती भगिनी पठितुमिच्छति भीमसेनस्तथेति उक्त्वा तां दिशं प्रति उपपद्यत यत्र ते पुरुषव्याघ्रा भ्रातरोऽस्य निपतिताः भीमसेनः तथा इति उक्त्वा तां दिशं प्रति गतवान् यत्र तस्य भ्रातरः पुरुषव्याघ्राः इव सदृशम् अस्ति
ते यत्र निपतिताः भूमौ पतिताः. So Bhimasena went towards that direction where his brothers had fallen. Okay, agree? Agini? तान् दृष्ट्वा दुःखितो भीमस्तृषया च प्रपीडितः अमन्यत महाबाहुः कर्म तद्यक्षरक्षसां. तान् दृष्ट्वा दुःखितः भीमः तृषया पिपासया च पीडितः पिपासया पीडितः अमन्यत महाबाहुः तद् यक्षरक्षसां तत् यक्ष अथवा राक्षसस्य कर्म कार्यम् इति सः चिन्तितवान्. समीचीनं. तान् दृष्ट्वा, तान् इत्युक्ते भ्रातॄन् दृष्ट्वा दुःखितः अभवत्. परन्तु तृषया च प्रपीडितः भीमः. अमन्यत अचिन्तयत् महाबाहुः. So he imagined, he guessed that looking at his brothers who had fallen there, he guessed that this is mostly the work of yakshas or rakshasas. So his guess is correct. Some yaksha or rakshasas who have done this. So Mohoday, तद्यक्षर क्षसां वा राक्षसां वा रक्षसां सम्यक् रक्षसां तद्यक्ष रक्षसां. सो रक्षसां सम्यक् वा राक्षसाम् अस्ति? राक्षसां न, राक्षसमिति सम्यक् न भवति, रक्षसामिति सम्यक्. तेलङ्गानामहोदय किं वदति? रक्षसां रूपं किम्? महोदय रक्षसां सम्यक्. रक्षसाम् इति पदस्य प्रातिपदिकं किं, रूपं किं, विभक्तिवचनं, लिङ्गं? रक्षसः इति प्रातिपदिकं. रक्षसाम् इस् द्वितीया विभक्ति, एकवचनं. रक्षस द्वितीया कर्म षष्ठी विभक्ति यक्ष रक्षसां षष्ठी विभक्ति. तर्हि प्रातिपदिकं लिङ्गवचन विभक्ति षष्ठी लिङ्गवचनं वचनं राक्षसः इति लिङ्गं
पुल्लिङ्गशब्दं रक्षस् पुल्लिङ्गशब्दम् किं लक्ष्मणः किं वदति? नपुंसकलिङ्गं रक्षः रक्षसी रक्षांसि इति नपुंसके तद्यक्ष रक्षसां रक्षसाम् इति राक्षस इति शब्दः अपि अस्ति तत्तु अकारान्तपुल्लिङ्गे इति राक्षस इति तदा षष्ठीविभक्ति अन्यत् भवति रूपं राक्षसानाम् इति यथा रामाणाम् इति तथैव राक्षसानां परन्तु तत्र रक्षस् इति शब्दः रक्षसाम् सो रक्षस् इति पदस्य अर्थः अपि राक्षसः भवति राक्षस एव तथा यक्षाः यक्ष इति एक विशेषगणः विद्यते so it's a species a special kind of yaksha like raksha is also another type. Having some special kind of living and also some special powers. अग्रे तेलङ्गाना महोदय वक्तुमिच्छति? महोदय चिन्तयामास ओके चिन्तयामास यत्र भीमसेन च चिन्तयामास च चिन्तयामास तदा योद्धव्यं ध्रुवम् अद्य मे स चिन्तयामास तदा योद्धव्यं ध्रुवम् अद्य मे अन्वयं कृत्वा विभजनं कृत्वा पठामः चेत् सः अद्यं मे इत्युक्ते मम ध्रुवं योद्धव्यम् अद्य मे युद्धं योद्धव्यं ध्रुवं योद्धव्यं तदा इति चिन्तयामास सः भीमसेनः मनसि अचिन्तयत् अद्य मया निश्चयेन तेन राक्षसेन यक्षेन सह युद्धं करणीयम् इति चिन्तयामास मनसि चिन्तयामास इति अर्थः भीमसेनः he thought that today he will fight with he will make war with or he will fight with Rakshasa definitely he will fight with the Yakshasa evam he was thinking in his mind anya padamasti pashyami tavat paniyam iti partho vrigodarah tadobhya धावत् पानीयं तावत् पानीयं पिपाशुः पुरुषर्षभः विभजनं कृत्वा एकवारं पठामि पश्यामि तावत् पानीयम् इति पार्थो यावत् पानीयम् इति पार्थ कुत्र पाश्यामि I said पाश्यामि पाश्यामि तावत् पानीयम् इति पार्थो मृगोदरः तदो अपि यावत् पानीयं पिपासुः पुरुष ऋषभः इति विभजनं कृत्वा पठनीयम् अन्वयं कृत्वा एकवारं पठामः अर्थं ज्ञातुं
पार्थो इति सम्बोधनं पार्थो वृगोदरः सम्बोधनं नास्ति पार्थः वृकोदरः पार्थः विशेष वृगोदरपदस्य विशेषणं पार्थः वृगोदरः तावत् पानीयं पास्यामि इति ततः पिपासुः पुरुषऋषभः अपि पानीयं अधावत् पार्थः वृगोदरः तावत् पानीयं पास्यामि इति ततः पिपासुः पुरुषऋषभः अपि पानीयम् अधावत् इत्युक्ते पार्थः इत्युक्ते राजकुमारः अत्र राजकुमारः वृगोदरः अपरनाम भीमसेनस्य अपरनामः वृगोदरः दट् इस् वुल्फ् बेल्लीड् ferocious eater. So even so much he eats, but his stomach always is looks like empty. So Parthaha Rajakumaraha Vrugodaraha Bhimasenaha Bhimaha Tavat Paniyam Pashyami Pradhamam Aham Yavat Ichami Tavat Paryantam Jalam Pipami Iti Chintitva Iti Pradhama Panti Arthaha Tadaha Pipashuhu Purusha Rishabhaha Api Paniyam Adavat Tadaha Pipashuhu Purusha Rishabhaha Api Paniyam Adavat Tadanantaram Pipashuhu Tasti Pipashaya Peditaha Bhimasenaha Purusha Rishabhaha Bhimaha अपरनाम पुरुष ऋषभः विशेषनाम पुरुष ऋषभः इत्युक्ते पुरुष ऋषभः इत्युक्ते ऋषभेषु पुरुषः बुल् अमंग द पुरुषः वीरपुरुषः ऋषभेषु भीमः अपि पानीयं जलसरोवरं लेक् पानीयम् अपि अदावत् क्रियापदम् अदावत् प्रति आगच्छत् तदनन्तरं पिपासुः तष्टि पिपासा अतीव तृषया पीडितः भीमसेनः पुरुषऋषभः भीमः अपि पानीयम् अदावत् the wolf bellied voracious eater Prince Bhima was very thirsty. He thought to drink water first before getting ready to fight with Yaksha or Ashariri or Rakshasa. Then the mighty warrior Prince Bhima rushed towards the lake to drink water. Idi slokasya artha. Is Rishabha and Dhruvamadya? Dhruvam Nishayena definitely means Dhruvam. Rishabha is bull. Rishabha is a bull, normal bull. Purusha Rishabha. Among them, he fights like a bull. That is Purusheshu Rishabha. Purusheshu Rishabha. Bull among the fighters. Am I correct, Mahodaya? Yeah. Okay. Pasyami tavat paniyam. So he thought, Dvamadhyame mama yoddhavyam tu asteva, yoddham tu karaniyameva. So I have to fight, I'm going to fight this Yaksha, Rakshasa, whoever has done this, he thought. But tavat paniyam pasyami iti saha chintayamasa artha vrukhodaraha.
Partha is Prutha Devyaha Putraha. इत्युक्ते कुन्तीपुत्रः. कुन्तीपुत्रः सः वृकोदरः भीमसेनः. So he thought, okay, let me first drink the water, then I am going to fight. It's going to take some time, so let me finish, because he was pipasu. तथा अभ्यधावत् पानीयं प्रति जलं प्रति अभ्यधावत्. गतवान् शीघ्रं पुरुषर्षभः नरसिंहः नरशार्दूलः. पिपासुः इत्युक्ते बहु तृष्णया पीडितः. पिपासुः अस्य पदस्य रूपं किं भवति? कन्नडरूपं महोदय. पाठ महोदय. लक्ष्मीकान्त महोदय. अन्नन्तं सन्नन्तप्रत्ययं सन्नन्तरूपं पिपासुः. किं लक्ष्मीकान्त महोदय, वाट्स् द क्वश्चन्? ध्रुवं शब्द आयतः फ्रम् ध्रुव. ध्रुवं has come because from dhruva, which is sthira, stable. Correct. Sthira means nischaya. Dhruvam means definitely, certainly. And it has come from dhruva. Who dhruva? Balaka dhruva? Taraka dhruva. The person dhruva. No. Who got Dhruva's name has come from this Dhruva. Balaka Dhruva's name is given from this Dhruva, Nischaya. Because he was determined. This has come from that star Dhruva, because that is constant. Star. Dhruva Nakshatram. Dhruvam. Okay, so then Pipasu, what is Sannanta? नास्ति महोदय. पिपासु इति पुल्लिङ्गशब्दं. पिपासु इति प्रातिपदिकं पुल्लिङ्गशब्दं. स्त्रीलिङ्गमपि अस्ति. पिपासु पिपासुः इति प्रथमाभक्ति पुल्लिङ्गशब्दे. कथं तस्य निष्पत्ति, कथं व्याकरणप्रक्रिया? सन्नन्त इत्युक्तं किम्? धातु का? This पिपासुः इति कोऽपि समस्तपदमस्ति खलु? समासः अस्ति खलु? समास न, उकारान्तपुल्लिङ्गे इत्युक्तं महोदय न पिपासु इति. बुभुक्षा जिज्ञासु. बुभुक्षु जिज्ञासु. परन्तु अत्र व्याकरणस्य तथा किमपि अस्ति चेत् तस्य मूले एकः धातुः भवति. रामश्चेत् रम धातुः भवति. पा धातु. पातुम् इच्छति. पातुमिच्छा भवति पिपासा. धातु सन् प्रत्यय योजनेन किं भवति? नूतनधातु. सन् प्रत्ययान्तपदं नूतनधातु. यथा पिपासति तथा पिपठिषति भवति. पिपासति बुभुक्षति. पिपासति धातु. न पिपास धातु. पा प्लस सन पिपास. Just pipas, not pipasu or not pipasa.
just pipas is a new dhatu, derived dhatu. Asati. Then you add this, what is that? Lang lakare, you add ting pratyaya, then it becomes pipasati. So it becomes new dhatu, and it can, adding the ting pratyas, it can take the kriyapada rupani. But now we want, this form is not kriyapadam. This is a Visheshana. Visheshana, no? Visheshana. Yes, namapadam, right? Pipaso, namapadam. Sabantam. Hmm. Sabantam, we want a pratipadikam. So pratipadikam to asti pipasu, ukaranta. Now dhatu asti, sannanta dhatu asti, pipas. Then to that, pratyaya is added, which is a pradanta krut pratyaya. Krut. iti. So pipasu iti rupam bhavati pratipadikam, then you come the sabantam. So kim nama pratyayasya? Just u pratyaya. krut pratyaya. Yata satra pratyaya, shanat pratyaya, they are all krut pratyaya, right? Like u is also one of them, krut pratyaya. Krudanta. So whether it is avyaya or not aware. Avyaya? No, pratyaya. No, pipasu. Pipasu is not aware. Visheshana. Visheshana. Visheshanam, or it doesn't need to be Visheshanam. It can, just pipasu can be also a padam. Pipasu, one who is thirsty. So it is prathama vibhakti ekavachana? Visheshana. Yes, prathama vibhakti ekavachanam. Pipasu bhimaha tatra gacchati. Yeah. So visheshana api bhavitum arhati khalu? Visheshanam bhavati. Atra It is Visheshanam like jidnyasu, jidnyasu. Jidnyasu. Jnatum ichchati. Okay, so Vrukodaraha, so meanings are given, and also Idanim api uktam. Big stomach. What else said Alangan Modi? You said something? Big stomach. Nasti. He eats so much, whatever he wants he could eat, but still his stomach appears to be empty, or it is sticking to the backside. It is not, there is no belly. There is no belly stomach. Voracious eater. He eats so much. Okay, so voracious eater. But still his udara is stomach. It looks like virga. Virga is the wolf. Like a wolf stomach, it looks like that. His stomach looks like that. His udara stomach looks like wolf. That's called wolf belly. Stomach looks like wolf's belly. What is wolf's belly means? As Mahodaya very aptly described, it is sticking to his back. Means it's very slim at the belly. It is not big pot belly. Though he eats a lot, because he is so strong and does all this exercise and workout, because of that his belly is slim, thin. Like we have the Mandodari, Mandaudari. Mandodari Ravanasya Patni Mandodari. Manda ityukte slim, thin. Manda. So she was thin, slim at the waist or the belly. It means she was beautiful. That is the lakshanam of a beautiful stree. Like that, Vrukodara Bhima also was strong and beautiful and
his abs, the belly was thin there. Rukodara. Generally people make it like he a lot of eating. No, it's not eating, but Rukodara, wolf belly is the slimness there. You see that the wolf belly or these hunting dogs, how their belly is thin there. So atra vrukodara, so vruka adhikam udara khalu, so vrukasya Yes. arthah kah? Vruka is a wolf. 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 Oh, wolf. Oh, okay. मृगस्य उदरः इति इव मृगस्य उदरः इव अस्ति करेक्ट् महोदय Correct. Vrukasya udaramiva yasya udaram sah vrukodara. Bahuvri. So it is a the udar is of udar of vruko is what kind of udara? Vruka is a wolf, right? Wolf, you know, what is it called in Marathi, Hindi? Kola or landga? I don't know. Kola kiva landga? So, like if you look उदर कसा असतं ते आत असतं का मोठा असतं at आत असतं अच्छा so that udara, like that, his udara stomach is also at, thin, slim at the waist, whereas his chest is wide. So Ganesh also is called Vrukodara, na? Ganesha's udar is also called as Vrukodara? No, Lambodara. Lambodara, sorry. Lambodara. So, Vrukasya udaramiva yasya udaram sah vrukodara. So, yes, Bahuri, but there is another one, because Vrukasya udaram, that udaram in between, that word is vanishing here, right? So there is another samasa for that. I don't remember that name now, but there is another one wherein in between word vanishes. It is not Vruka eva udaram nasti yatra. His belly is not like wolf. It is like belly of udaram. Belly of his udara is like belly of Vruka. So we need the full Vrukasya udaram eva yasya udaram. So that in between udara is taken out. So it just become Rukodara. For that there is another samasa. Oh, okay. Then it has, after that it can become Bahuri. But in between, first there is another samasa, where one in between word vanishes. Not as Vrukaha udara, Not Vrukasya eva udaram matya nasti. Vrukasya udaram iva yasya udaram. Tasya eva udara. Tasya iva sadrusham. Eva. Vrukasya eva. Vrukasya udaram iva. can I read? लोपी कर्मधारे मध्यमलोपी मध्यमपदलोपी कर्मधारे I will try to read. Bhagini, do you have any other example if you have looked up Madhyamapadalopi? I remember before. शाकपार्थिवः Shakaparthiv, correct. That is a famous example there. शाकपार्थिव. शाकप्रियः पार्थिवः तत् प्रियः लोपः भवति. So that becomes Shakaparthiv. Whenever some these such words come, I had remembered other words also before, not only Shakaparthiv, but now I don't remember. But Shakaparthiv is the one, that's the example given in those Sandhi books. Shakapriyah Parthiva means the king who loves vegetables. Oh. Shakapriyah, Shakam, yes, Priyah Parthiva, right?
So then the Samastapadam bhavati Shaka Parthiva. Means like it is like a vegetable king. It's not a vegetable king. King who loves vegetables. So that loves Priya Shabda is Lopa bhavati. One more Mahoday, Deva Brahmanah, Deva Pujaka Brahmanah. Like this, these are shortcuts. Yeah. Panchavimshatihi Chayataruhu. Chayataruhu. Parnashala. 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 तस्य विग्रहवाक्यं किमस्ति? पर्णनिर्मितशाला. पर्णनिर्मितशाला. अग्रे लक्ष्मीकान्त महोदय वदतु. पठतु. यक्ष उवाच मा तात साहसं कार्षीर्मम पूर्वपरिग्रह प्रश्नान् उक्त्वा तु कौन्तेय ततः पिब हरस्व च. मा तात संबोधन. साहसं कार्षी means before doing. Karshi means before doing. No, that together. Ma karshihi means ma karotu. First ma is there, and then before doing together. Ma karshihi becomes ma karotu. Ma karotu. Mama purva parigraha. Parigraha means before Grahitum? Purva parigraha. Before grahanam karotu? पूर्वम् एव मया अस्य सरोवरस्य ग्रहणं कृतवान् अस्मि. Means I have already established my ownership on this sarovar. प्रश्नान् उक्त्वा प्रश्न उक्त्वा अनन्तरं तु कौन्तेय हे कौन्तेय ततः पिब and harasvacha. You drink and then take. Yeah. Is it like Yes. Prashnan uktva. First answer my questions. Kaunteya, hey Kunti Putra. So the Yaksha knows who these people are. Kaunteya. Okay. You want to read the next one also? वैशम्पायन उवाच एवम् उक्तः ततो भीमो यक्षेण मित तेजसा अविज्ञायैव तान् प्रश्नान् पीत्वैव निपतातः. वैशम्पायन the sandarbha I could not get. So it is the Rishi who is writing this Yaksha Prashna? No, Rishi, Vaishampayana Rishi, who is narrating this Mahabharata story. Evam Ukta. Like this, Ukta means talk or Bhashanam Karotu. Tato Bhimo. Tata Bhimaha Yakshena ita Tejasa. I could not understand what it is. Yakshena Amita Tejasa. Amita Tejasa. Amita. So I could not get the meaning. Yaksha of Yaksha Amita Tejasa. Amita means Amita. Amita. Enormous. Mita, Amita. Unlimited.
Amita means limited. Limited. Maryadit. Amita tejasa. Tejas means Teja. tej, kanti. Kanti. तेजसा इति तृतीया विभक्ति यक्षेण इति पदस्य विशेषणम् अमित तेजसा यक्षेण yaksha who was having full of this kanti tejas by that yaksha Bhima was said like this evam muktaha means Bhima was told like this, like what? First answer my question and then drink. That is how Bhima was told. But Bhima what he did avijñāya eva avajñāya atha avajñāya avajñāṃ krutva means tasya vachanam ashrutva eva anantaram tan prashnan avajñāya. He ignored those questions, he didn't care. Pitva eva and drank the water. Yeah, pitva. And he fell down. And he fell down. Yeah, he fell down. Okay, we'll read one more. Anybody want to read? No, they want to read the 39. ततः कुन्तीसुतो राजा विचिन्त्य पुरुषर्षभः समुत्थाय महाबाहु दह्यमानेन चेतसा. So कोऽपि न प्रत्यागतवान् तर्हि कुन्तीसूतः राजा युधिष्ठिरः चिन्तनं करोति समुत्थाय महाबाहुः दह्यमानेन चेतसा. समुत्थाय महाबाहुः दह्यमानेन चेतसा. समुत्थाय. So कुन्तीपुत्र राजा युधिष्ठिरः चिन्तनं करोति समुत्थाय महाबाहुः दह्यमानेन चेतसा. महाबाहुः दह्यमानेन न अवगच्छामि. किं महाबाहुः इति ज्ञायते. दह्यमान इत्युक्ते किं? दह्यमान दहति, शत्रुं दहति अथवा शत्रुं दहनं करोति. शत्रोः दहनं करोति. शत्रु इति किमपि नास्ति इत्येव. दह्यमान केवलं दह्यमान इति, शत्रुदहनं नास्ति. दह्यमान केवलं दह्यमानेन चेतसा. बहु तापः अस्ति. चेतसा इत्युक्ते मनसा एव. मनसि बहु दहनं भवति, बहु दुःखग्रस्तः अस्ति, शोकग्रस्तः सः. समुत्थाय परितापनं भवति तस्य. सः समुत्थाय इत्युक्ते उत्थाय. उत्थाय इत्युक्ते सः उत्तिष्ठः उपरि. अपतत् तस्य ततः विरुद्धपदं विपरीतपदम् उपरि उत्थाय. उत्थाय कुतः उत्थाय मीन्स् दिस् इस् वाट् इस् हेपनिङ्ग्. कुन्ती सुधा राजा युधिष्ठिरः. इदानीं युधिष्ठिरस्य कथा. युधिष्ठिरः किं करोति? सः विचिन्त्य किम् अभवत् इति चिन्तनं कृत्वा कुन्तीसुतः राजा युधिष्ठिरः सः परितापम् अभवत्, दुःखम् अभवत्. सः समुत्थाय उपरि यत्र सः उपवेशनं कृतवान् आसीत् कुत्रचित् वृक्षस्य अधः, इदानीं समुत्थाय उपरि उत्थापनं कृत्वा अनन्तरं उपरि उत्थाय इदानीं गन्तुं सः सिद्धः भवति. तत्र जलं प्रति, जलाशयं प्रति गन्तुं सिद्धः भवति. अनन्तरं
अपेतजन् निर्घोषं प्रविवेश महावनं रुरुभिश्च वराहैश्च पक्षिभिश्च निषेवितं. सो अपेतजन निर्घोषं प्रविवेश महावनं रुरुभिश्च वराहैश्च पक्षिभिश्च निषेवितम्. So अपेतजन निर्घोषं प्रविवेश अपेतजन निर्घोषम् इति त्यजतु. मुख्यवाक्यं किमस्ति? सिम्पल्. महावनं प्रविवेश. तस्य अर्थः महावनं प्रति गच्छति. महावनं तस्य प्रवेशनं कृतवान्. कीदृशमहावनम्? अपेतजन निर्घोषं. Silent way. रुरुभिः वराहैः प्राणिनः नाम्नि ऐ थिङ्क्. रुरुभिः वराहैः पक्षिभिः सर्वे वसनं कुर्वन्ति निषेवितं मीन्स् निर्वसनं करोति. नीति निष्कासयामश्चेत् नीति उपसर्गः अस्ति चेत् किं भवति? इफ् यु रिमूव् नी सो शेवितं वितौट् घोषं निर्घोषम् उपरि अस्ति. इदानीम् अन्तिमपदमस्ति निषेवितम् इति. नीति निष्कासयामश्चेत् वाट् रिमेन्स् इस् सेवितं. Sakara becomes shwa without any jana. So okay. Apeta means without a jana. One sarvanam mruganam okay. Sevitam means they are basically living there. Providing. Not providing. Sevitam means they basically they are living there. Vasitam ityeva arthava. But it's sevitam means it's not exactly full of them. Supported. Yeah, but meaning is same. Like it's full of these. Ruru is a type of deer. And what? Ruru, Varaha, Pakshivihi. Wild boars and Pakshi. All these Pakshis. Then Apeta Jana Nirghosham. Jana Nirghosha means what? Jana Nirghosham. Apeta Jana Nirghosham. What is Nirghosha? Uchchaihi Udghosham. So Uchchaihi Shabdam Uchchaihi Shabdam Krutva. कृत्वा न शब्दः एव घोषः. उच्चैः उच्चः शब्दः. उच्चशब्दः घोषः. उच्चैः शब्दः घोषः अथवा उच्चैः रवः घोषः इति. निर्घोषः इत्युक्ते पुनः शब्दः उच्चैः शब्दः. जननिर्घोषः इत्युक्ते जनानां शब्दः. अपेत अप इत अप प्लस् इत अप इति उपसर्गः. इत इति यथा क्तान्तपदमस्ति यथा गत इति. इ इत्युक्ते गच्छति. एति इति. इत इत्युक्ते गच्छति. परन्तु अप इत इत्युक्ते निर्गत. निर्गतजनशब्दं तादृशं महावनं प्रविवेश. तत्र जनाः न आसन् महावने इत्युक्ते तत्र जनानां शब्दः अपि नासीत्. शब्देन विहितं
विहितं न निहतम् इत्युक्ते शब्द किं निःशब्दमासीत् महावनं जनानां शब्दस्तु नासीत् परन्तु मृगाणां पक्षिणां च शब्दस्तु आसीत् तत्र केवलं जनरहितं महावनं प्रविवेश सः निर्घोष means निःशब्दः निर्घोष is महाशब्द अपेत means महाशब्द like घोषणा घोष भवति but apeta means divide of this jana loka jana shabda people's sound divide of people's sound so no human being was living in that vana so there was no sound nobody was wandering around there human being except this ruru varaha pakshi etc they were living there so that kind of aranyam he entered okay samapayamagya namaskaraः नमस्कारः Thank you. धन्यवादः महोदय नमस्कारः नमस्कारः धन्यवादः